இன்று சனிமஹாப்பிரதோஷத்தில் வர்ணகிருத்தசிவஸ்தூத்திரம் பாராயணம் கல்யாணசைல பரிக்கல்பிதாமுகா மௌர்வீகிருத்தகிளமகோரகநாய காய பித்வீர கமலாபதிசாய காய காலாச மத்தியநிலையாய் ஷிவாய भक्ताति भंजन भक्ता भराय पर कालाकांकितकराय भूधेशुवनत्रय कारणा काला से मध्य निलयाय नम शिवाय भूदार मूर्ति परीमृग्य पदाबुज हमसाब्ज संभव सदूर सुमत्तकाय ज्योतिर्मय स्फीरितदिव्यवपुर्धराय हालास्य मध्यनिलयाय नमः शिवाय कादम्बकाननिवासकुतूहलाय कान्तार्दपागकमनीयकलेबराय कालान्तकाय करुणामृतसागराय हालाय मध्यनिलयाय नमः शिवाय विश्वेश्वराय विबुधेश्वरपूजिताय विद्याविशिष्टविदितात्मसुवैभवाय विद्याप्रदाय विमलेन्द्रविमानकाय हालास्य मध्यनिलयाय नमः शिवाय सम्पत्प्रदाय सकलागममस्तकेसु सङ्घोषितात्मविभवाय नमः शिवाय सर्वात्मने सकलदुःखसमूलहन्ते हालास्य मध्यनिलयाय नमः शिवाय गङ्गाधराय गरुडध्वज वन्दिताय गण्डस्फुरद्भुजगमण्डलमण्डिताय गन्धर्वकिन्नरसुकीतगुणात्मकाय हालाय मध्यनिलयाय नमः शिवाय स्वानिं प्रगृह्य मळय त्वज भूभ पुत्र्याक्पाण्डेश्वर परमेश्वरो य तस्मै जगत्प्रथित सुन्दर पाण्ड्यमाने आलास्य मध्यनिलयाय नमः शिवाय गीर्वाणदेशिकगिरामपि दूरगं वक्तुं महत्त्वमिह को शम्भो समश्व भगवच्छरणारविन्दभक्त्या कृतां तुतिमिमां मम सुन्दरे स इति श्रीहालाशय महात्म्येवर्णकृतशिवस्तोत्रं सम्पूर्णम्